स्वस्ताय स्वस्तेन इन्द्रो वेदशर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रीखद्दशवामरुतः प्रसन्ने मातरः शुभं जावानो वेदथे सुजगमायः अग्रजीवामनवः शोरश्चक्षो विषमेन्नोद्देवा आवेशागे मन्यहं भद्रं कर्णेभिः तोडयावदेवात् भद्रं पश्येमक्षभिर्जयत्राः स्थिरिरङ्गैतिष्ठवाहं सस्तनो देवशीमहि देवहितं यदायोः शतमिन्योः शरीरो अन्तदेवाः जत्रा नसचक्राः जरशैतनो नाम्मा पुत्रा सयत पितरो भवन्तु मानो मध्यारिखरार्यन्तोः आदितिर्धौरदितिरन्तरिक्षमादितिर्माता शपिता शपुतराः विश्वेद्देवा यदितिर्पञ्चजनः यदितिर्जातमादितिर्जनित्वं नाद्यौहौ शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेवाः श्यामा शान्तरे यतो यथा समीहसे ततोर्नो अभयं कुरु सन्न्यः कुरु प्रजाभ्योर्भयन्यः पशुभ्यः सुशान्तिर्भवतु सर्वा आरेष्टु सुशान्तिर्भवतु।